सर्वे नमो नमः। हरे कृष्ण। मम संस्कृतं शास्त्रं पठितुम् इच्छामि। मम नमस्कारः। अहं संस्कृतं शास्त्रं पठितुम् इच्छामि। चिन्तयति किं करोमि। संस्कृतं मधुरं भाषा, संस्कृतं कठिनमपि। किं करोमि। शास्त्र अनेकानि शास्त्रं संस्कृत भाषा मुनियः संस्कृत भाषायां लिखितवान्। अचानक वन्दना भगिनी आगच्छति संस्कृतं पाठयति। भगिनी सरलं सम्यक् संस्कृतं भाषा स्वल्पं व्याकरणम् अपि पाठयति। वयम् आनन्देन पठामः। संस्कृतं शिक्षा कर्तुम् इच्छामि। चेष्टां करोमि। धन्यवादः भगिनी। सम्यक् भगिनी। वयम् अक्टोबर् मासे आरम्भं कृतवन्तः किल? इदानीं केवलं सप्ताहे एकं दिनं वयं पठितवन्तः, तदपि केवलं 40 निमिषाः वा तावदेव। इदानीं केवलं वयं बहु लघु एव पठितवन्तः, सर्वमपि पठितवन्तः इति नास्ति। बहु लघु, केवलम् एकं दृश्यं दृष्टवन्तः। संस्कृतं सरलम् इति एव केवलं ज्ञातवन्तः। इदानीम् अग्रे अग्रे इतोपि पठामः, अग्रे सम्यक् अवगच्छामः, सम्यक् वदामः, सम्यक् शास्त्रं पठामः। धन्यवादः भगिनी। हरे कृष्ण। नमो नमः। गतवर्षे जुलाई मासे पूर्व अहं संस्कृत किञ्चित् न जानामि। जुलाई मासे तः मार्च पर्यन्तं स्वल्पं स्वल्पं संस्कृतं जानामि। लघु लघु वाक्य जानामि। संस्कृतम् एव बहु अध्ययनं कुर्मः, परन्तु सम्यक् नास्ति। स्वल्पं स्वल्पम् अहं व्याकरण अपि पठामि, एवं सम्भाषणम् एव कुर्वन्ति। सम्यक् भगिनी, भवती सम्यक् वदति। अन्यभाषायां यदि किमपि वक्तुम् इच्छति चेत् वदतु, चिन्ता नास्ति। जनाः अवगच्छन्ति भवती किं वक्तुम् इच्छति अपि, तदपि सम्यक् भवति। चिन्ता नास्ति भगिनी। अब मतलब उसका कि श्लोका जैसे हैं, उनका मतलब समझ में आने लग गया है, जो पहले बिल्कुल भी नहीं पता होता था। धन्यवाद माता जी। धन्यवादः डिम्पल् माताजी। अहं करोमि इदानीम्। आरम्भतः अहं संस्कृतसम्भाषणवर्गं न स्वीकृतवती।
मम पतिमहोदय एव आरम्भतः स्वीकृतवान्। अहं यदा गृहकार्यं करोमि तदा एव कक्षां शृणोमि। अहं चिन्तयामि वन्दना भगिनी बहु सम्यक् पाठयति। बहुवारं मम जननी इव बहु सहनेन बहुवारं भवती पाठयति। अहमपि किञ्चित् श्रद्धया नियमेन वर्गं स्वीकरोमि इति चिन्तयति। अतः परम् अहं सम्भाषणवर्गं नियमेन स्वीकृतवती। माताजी सर्वदा वदति संस्कृतं सरलं, बहु सरलं। किञ्चित् अभ्यासं करोति चेत् बहु सम्यक् संस्कृतम् आगच्छति इति वदति सर्वदा। अहमपि प्रयत्नं करोमि। यावत् माताजी पाठयति तावदेव अहं जानामि। आङ्ग्लभाषा अपेक्षया संस्कृतं सम्पूर्णम्। अहं पठितुम् इच्छामि। I request Mataji to continue these classes if possible. And that is our only request. And we are very grateful to Mataji. बहुवः धन्यवादः माताजी, बहुवः धन्यवादः राधिकावल्लभ प्रभुजी। भगिनी भवती सम्यक् संस्कृतेन भाषणं करोति। मम अपेक्षया अपि भवत्याः सामर्थ्यम् अधिकम् अस्ति इति अहं चिन्तयामि। भवती अग्रे अग्रे प्रयत्नं करोतु, पाठयतु अपि। भवत्याः सामर्थ्यम् अस्ति। प्रभु सा इदानीमेव संस्कृतं पठितवती इति सा वदति। अहं न चिन्तयामि। अहं चिन्तयामि सा जानाति संस्कृतं पूर्वतः एव, परन्तु सा वदति अत्र एव पठितवती। सम्यक् भाषणं करोति, सम्यक् सर्वम् अवगच्छति। तस्याः सामर्थ्यम् अस्ति। अग्रे पठति चेत् बहु सम्यक् भवति। धन्यवादाः भगिनी। भवती बहु सम्यक् वदति। बहु मधुरम् अस्ति श्रुत्वा। अतः अहं वर्गं स्वीकृतवती। धन्यवादाः माताजी। इदानीं हंसिनी एकं गीतं गायति। तदनन्तरं प्रभुजी अपि वदति किल स्वानुभवं न? प्रभुजी अन्ते। आमाम्, अस्तु अस्तु। मुखं चन्द्राकारं नेत्रे कमलम् एव हस्ते वेणुः अस्ति लघुः रज्जु च कृष्णाय हि कृष्णाय हि कृष्णाय हि रे कृष्णाय हि कृष्णाय काचं काष्ठं नारमावहे कृष्णाय हि कृष्णाय कृष्णाय हि रे कृष्णाय हि कृष्णाय हि कृष्णाय हि रे भ्रमणं नित्यं गानं सम्यक् चलामः भरत विठ्ठल वार्तां मुहुः स्मरामः कृष्णाय हि कृष्णाय हि कृष्णाय हि रे कृष्णाय हि कृष्णाय हि कृष्णाय हि रे।
उत्तमं हंसिनी। हंसिनी मधुरं गायति किल? आम्, हंसिनी कथामपि वदिष्यति। आम्, सम्यक्, उत्तमं हंसिनी, धन्यवादाः। कथम् अनन्तरं वदति माताजि। इदानीम् अहं परस्परसम्भाषणं कुर्मः। प्रथमं शर्मिला भगिनी, जनकराज प्रभुजी करोतु। अनम्यूट करोतु माताजि। नमो नमः। नमो हम्म, भवान् भवन् भवतः नाम किम्? मम नाम जनकराजदासः। भवतः कुत्र वसति? अहम् अमेरिकादेशे टेक्सास् राष्ट्रे मिड्लेण्ड् नगरे वसामि। भवान् किं कार्यं करोति? अहं यन्त्रिक अभियन्त्रण कार्यं करोमि। कार्यस्थले यानं व्यवहारं करोति वा? आं माताजि। किं यानम् अस्ति? कारयानं। कार्यं। तत्र नगरे किं ऋतु अस्ति? आं माताजि। ऋतुः अत्र ऋतुः सम्यक् अस्ति माताजि। अधिकम् उष्णं नास्ति, अधिकं शीतं नास्ति, सम्यक् अस्ति। कति जनाः परिवारे अस्ति? मम गृहे जनचतुष्टयम् अस्ति। संस्कृतं कथम् संस्कृत पठित्वा कथम् अनुभव भवति? सम्यक् माताजि, वन्दना माताजि। सम्भाषणकक्षा अद्भुतमस्ति। धन्यवादः माताजि। अनन्तरं संस्कृत पठितुम् इच्छति? अनन्तरं भविष्यत्काले संस्कृतं पठितुम् इच्छति वा? आं माताजि, प्रयत्नं करोमि। धन्यवादः। अनन्तरं मिलामः। धन्यवादः। उत्तमं, सम्यक् प्रभुजी, शर्मिला भगिनी, सम्यक्, उत्तमम्। सर्वेषामपि सामर्थ्यं बहु सम्यक् अस्ति। सर्वे संस्कृतेन भाषणं कुर्वन्ति इति दृष्ट्वा महान् सन्तोषः। धन्यवादाः। अस्तु भगिनी, अग्रे नयतु। इदानीम् अहं प्रतिवेश्यः मध्ये सम्भाषणं शृणोमि। डिम्पल् भगिनी। हरे कृष्ण भगिनी। बहुदिनानि भवती न पश्यति, भवती कुत्र गच्छति? हरे कृष्ण डिम्पल् भगिनी, भवती कथम् अस्ति? अहं ग्रामं गच्छामि। अहं सम्यक् अस्ति। भवती किमर्थं ग्रामं गच्छति? का विशेषः अस्ति?
मम जनकस्य गृहे श्रीमद्भागवतं सप्ताहः अस्ति, अतः अहं मम जनकस्य गृहे ग्रामं गच्छामि। शोभनं। ग्रामं भवती किं करोति? अत्र अहं प्रतिदिनं श्रीमद्भागवतं प्रवचनं शृणोमि, प्रसादं स्वीकृतवती। कथां बहु सम्यक् अस्ति। कति जनाः आगच्छन्ति? बहवः जनाः आगच्छन्ति। बहवः जनाः आगच्छन्ति। भवती प्रसादं ददातु। मम गृहे कदा आगच्छति? क्षम्यतां भगिनी, अद्य अहं किञ्चित् कार्यमस्ति। अहं श्वः आगच्छति भवत्याः गृहे। धन्यवादः मा। धन्यवादः। पुनर्मिलामः भगिनी। धन्यवादः। इदानीम् वयं सर्वे एकं कथां वदामि। जनकराज प्रभुजी एकं कथां वदति। चतुरः काकः कथम्? एकः काकः अस्ति। काकस्य पिपासा भवति। अत्र पश्यति जलं नास्ति, तत्र पश्यति जलं नास्ति। काकः वनं गच्छति। काकः एकं घटं पश्यति। घटे स्वल्पं जलमस्ति। जलम् अधः अस्ति। काकः कृष्णं चिन्तयति। कृष्ण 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 किं करणीयं किं करणीयम्? एकः उपायम् आगच्छति। काकः एकं स्थिलाखण्डं आनयति, घटे स्थापयति। पुनः पुनः शिलाखण्डम् आनयति, घटे स्थापयति। जलम् उपरि उपरि आगच्छति। काकः जलं पिबति, हरि हरि बोल इति गच्छति। उत्तमं, सम्यक्। अद्य लीला भगिनी नास्ति, तथापि प्रभुजी सम्यक् वदति। उत्तमं, चिन्ता नास्ति। विनोदं करोमि प्रभुजी। उत्तमं, महान् सन्तोषः। सम्यक्। शर्मिला माताजी, भवती कथं वदति वा? साधुः मूषकः कथा। एकं वनमस्ति, वने आश्रमम् अस्ति। आश्रमे साधुः वसति, मूषकः अपि वसति। साधुः प्रतिदिनं मूषकस्य कृते भोजनं ददाति। मूषकः आनन्देन खादति। मूषकः कृतज्ञ। रात्रिकाले एकः चोरः आगच्छति। चोरः जानाति आश्रमे एकः लघु सुवर्णः विग्रह अस्ति। विग्रह किं चोरयामि इति चोरः चिन्तयति। बहिः तिष्ठामि, रात्रि भवति, अहं रात्रि भवति, अनन्तरम् अहं चोरयामि।
विग्रह चोरयामि। मूषकः अत्र तत्र अटति। मूषकः चोरः पश्यति, चिन्तयति, किम् आगच्छति चोरः, अहं पश्यामि, निद्रां करोमि न। द्वे तिष्ठति, रात्रि भवति, रात्रिकाले चोरः अग्रसरः अग्रसर करोति, आश्रमे गच्छति। मूषकः अपि तस्य आश्रमे गच्छति। चोरः विग्रह नेतुम् इच्छति। मूषकः पश्यति, चोरः विग्रह ग्रहणं करोति, सः चोरः दशति, वारं वारं दशति। चोरः भीति भवति, चोरः चिन्तयति सर्पः अस्ति, अहं अत्र न तिष्ठामि। चोरः पालयति। मूषकः सन्तुष्टः, मूषकः स्वयं गुहां सः गुहां गच्छति, शयनं करोति। समाप्तम्। उत्तमं भगिनी, सम्यक्, बहु सम्यक्। अहम् एकं कथां वदामि। कथायाः नाम अहङ्कारी काकस्य कथा। एकः काकः अस्ति। काकस्य बहु बुभुक्षा भवति। काकः अत्र पश्यति, तत्र पश्यति, अतः एकां रोटिकां पश्यति। काकः शीघ्रं गच्छति, गत्वा रोटिकां गृह्णाति, वृक्षस्य उपरि उपविशति। एकः शृगालः अस्ति। शृगालस्य कृते अपि बुभुक्षा अस्ति। शृगालः अत्र पश्यति, तत्र पश्यति, दूरे वन्ने उपरि काकं पश्यति। शृगालः चिन्तयति, एषः अहङ्कारी काकः इति चिन्तयति, काकस्य समीपे गच्छति। काकस्य समीपे गत्वा वदति, ओ काकः, भवान् बहु सम्यक् गायति, कृपया एकवारं गायतु इति वदति। काकः चिन्तयति, आहा, अहं बहु सम्यक् गायामि, अहं प्रसिद्धा अस्मि इति चिन्तयति। यदा काकः मुखम् उद्घाटयति, तदा काकस्य मुखे रोटिकां पतति। शृगालः शीघ्रं रोटिकां गृह्त्वा धावति। उत्तमं भगिनी। भवन्तः संस्कृतेन भावम् अपि प्रदर्शयन्ति, तद् दृष्ट्वा महान् सन्तोषः। उत्तमं, सम्यक्। सिंपल माताजी। आम माताजी। साधूनां जीवनम। गंगा नद्या तीरे एक साधु अस्ति। सः साधु बहु उपकारं करोति। यः उपकारं करोति तस्य अपि उपकारं करोति। एकस्मिन् दिने साधु स्नानं कर्तुं नदी गच्छति। नदी प्रवाहे एकः वृश्चिकः अस्ति। सः साधु वृश्चिकं पश्यति। साधु वृश्चिकं हस्तेन गृह्णाति,
तीरे स्थापयितुं प्रयत्नं करोति, किन्तु वृश्चिकः साधुः हस्तं दशति। साधुः त्वं पतति, वृश्चिकः जलं पतति। किन्तु पुनः साधु वृश्चिकं हस्तेन गृह्णाति, तीरे स्थापयन्तु प्रयत्नं करोति, पुनः वृश्चिकः हस्तं दशति। एवम् अनेकवारं भवति। साधु वृश्चिकं गृह्णाति, वृश्चिका साधुं दशति। नदीतीरे एकः जनः अस्ति, सः एतत् सर्वं पश्यति। सः साधुं पृच्छति, साधु महाराज, एषः वृश्चिकः दुष्टः, सः पुनः पुनः दशति, भवान् किमर्थं तं हस्तेन गृह्णाति? वृश्चिकं त्यजतु। तदा साधु वदति, वृश्चिकं शूद्रः जन्तुः, तस्य स्वभावः, सः स्वस्य स्वभावः न त्यजति। अहं तु मनुष्यः, अहं मम परोपकार स्वभावः कथं त्यजामि? यः अपकारिणाम् अपि उपकारं करोति, सः एव साधु भवति। समाप्तम्। सत्यं, सम्यक्, उत्तमम्। इदानीं हंसिनी एकां कथां वदति। कथायाः नाम मूढः शृगालः। एकः शृगालः अस्ति। शृगालस्य बुभुक्षा भवति। भोजनम् आवश्यकम्। अत्र पश्यति भोजनं नास्ति, तत्र पश्यति भोजनं नास्ति, पुरतः पश्यति भोजनं नास्ति, पृष्ठतः पश्यति भोजनं नास्ति, वामतः पश्यति भोजनं नास्ति, दक्षिणतः पश्यति भोजनं नास्ति, अधः पश्यति भोजनं नास्ति, उपरि पश्यति द्राक्षाफलमस्ति, द्राक्षाफलं सम्यक् अस्ति। शृगालः कृष्णं न चिन्तयति। द्राक्षाफलम् उपरि अस्ति। शृगालः एकवारं कूर्दति, द्राक्षाफलं न प्राप्नोति, द्विवारं कूर्दति, त्रिवारं कूर्दति, पुनः पुनः कूर्दति, द्राक्षाफलं न प्राप्नोति। शृगालः चिन्तयति, द्राक्षाफलं न सम्यक् नास्ति इति गच्छति। उत्तमं हंसिनी। शृगालः कथम् उत्पतति? एकवारम् उत्पतति, द्विवारम् उत्पतति, हा? हंसिनी कतिवारम् उत्पतति? उत्तमं। हंसिनी मम गृहम् आगच्छति वा? आम्, उत्तमं हंसिनी, धन्यवादाः। हंसिनी बहु सम्यक् वदति। धन्यवादः। भवत्याः भगिन्याः नाम किं? हंसिनी। हंसिनी लज्जाम् अनुभवति। एतस्याः नाम मन्मय मुरारी भवति। मन्मय मुरारी प्रभुजी। ज्येष्ठा पुत्री नाम हंसिनी कृष्ण, अनुजा पुत्री नाम मन्मय मुरारी। बहुत सुन्दरं नाम अस्ति। धन्यवादः। इदानीं वयं सर्वे मिलित्वा एकं नाटकं करोमः।
चत्वारि मित्राणि मिलित्वा अन्यत्र गमिष्यन्ति। द्वे मित्रे एतत् विषयं जानाति, अन्यद्वे एतत् विषयं न जानाति। सर्वे लीला भगिन्याः गृहे मिलति। डिम्पल माताजी। वयम् अत्र किमर्थम् आगच्छामः? अहं न जानामि, लीला भगिनी पृच्छतु। भवती? वयं किमर्थम् आगच्छामः? अहं रामायण प्रवचनार्थं मन्दिरं गच्छामः। रामायणं शास्त्रम् अस्ति, इतिहासम् अपि अस्ति। वाल्मीकि महर्षिः लिखितवान्। वाहनम् अस्ति वा? वयं कदा आगच्छत्वा? यानं नास्ति। जानामः। अहं चलामि न चलामि, अहं न चलामि। चिन्ता मास्तु, स्थानं दूरं नास्ति। सायंकाले शीतं भवति। वयं चलामः, क्लेशः न भवति। सर्वे शीतवस्त्रं स्वीकरोतु, रात्रि भवति। प्रवचनं रात्रिकाले समाप्तं भवति, अतः शीतवस्त्रम् अवश्यं स्वीकरोतु। शीघ्रं गच्छन्तु, विलम्बः भवति। सम्यक् इतिहासः। प्रभु रामः, माता सीता च कथाम् अद्भुतं। रावणं वधः अनिवार्यं। रावणं वधः अनिवार्यं। अन्ते सत्यं जयति भवति। जयं भवति, अन्ते सत्यं जयं भवति। समाप्तम्। सम्यक्, उत्तमम्। हंसिनी किमपि वदति वा? इतोपि गीतं गायति वा? अस्तु, पूर्णतारा भगिनी, समयः अस्ति चेत् कृपया वीडियो ऑन करोतु, वदतु इदानीं कथम् अनुभवति। सर्वे इदानीं संस्कृतेन प्रभुजी, पूर्णतारा भगिनी पूर्वम् आगतवती, अनन्तरं केनापि कारणेन अग्रे पठितुं न शक्तवती। इदानीं सा आगच्छति अद्य। कथम् अनुभवति पूर्णतारा भगिनी? वदतु इदानीं सर्वेषां संस्कृतभाषणं दृष्ट्वा। अस्ति वा पूर्णतारा भगिनी? हरे कृष्ण, धन्यवाद। हिंदी भाषया वदतु भगिनी, चिन्ता नास्ति। सर्वे सम्यक् अस्ति। अहं कृतज्ञ अस्ति। Everyone was excellent, and I am very fortunate that I got opportunity to learn a little bit. Aham उत्तम शिष्य नास्ति,
अहं प्रयत्नं करोमि and I'm very happy whatever little I could learn. भगिनी, अ, ये संस्कृतम् इच्छन्ति ते सर्वे उत्तमजनाः एव। भवती संस्कृतम् इच्छति, भवती अपि उत्तमा एव। धन्यवाद। प्रभुजी, भवान् किमपि वदति इति प्रार्थयामि। माताजी हंसिनी एकं गीतं गायति। आम्, निश्चयेन। विजि किमपि वक्तुम् इच्छति चेत् कृपया वीडियो ऑन करोतु, अनम्यूट कृत्वा वदतु। हंसिनी तावत् गायतु। आम्, सम्यक्। कृष्ण कृष्ण आमम्ब दुग्धं पिबति नाम्ब मुखमुद्घाटय ह ह कृष्ण कृष्ण आमम्ब मृत्तिकभृक्तानाम्ब मुखमुद्घाटय ह ह ह ह ह ह ह सम्यक्, उत्तमम्। उत्तमम्। आम् प्रभुजी। प्रभुजी म्यूट अस्ति, ध्वनिः नास्ति। हा, श्रूयते वा? अहमपि संस्कृतसम्भाषणस्य छात्रः एव। सर्वे छात्राः डिम्पल भगिनी, शर्मिला माताजी, जनकराज महोदय, लीला विलासिनी माताजी, पूर्णतर राधा माताजी, सर्वेषां छात्राणां कृते अहं कृतज्ञता व्यक्तं कर्तुम् इच्छामि। प्रतिसप्ताहे संस्कृतसम्भाषणवर्गे सर्वे छात्राः उत्साहेन भागं कृतवन्तः। अतः सर्वेषां कृते अहं कृतज्ञता व्यक्तं कर्तुम् इच्छामि। तदनन्तरं वंदना भगिनी, वंदना माताजी, वंदना भगिन्यां कृते अपि कृतज्ञता व्यक्तं कर्तुम् इच्छामि। प्रति सप्ताहे बहु उत्साहेन निस्वार्थभावनेन वंदना भगिनी संस्कृतसम्भाषणं पाठितवान्। 3-4 लोग या 4-5 लोग ऐसा ही अटेंड कर रहे थे, पर फिर भी माता जी बहुत उत्साह से काफी महीने से पढ़ा रहे हैं। इससे मुझे भी बहुत प्रेरणा मिलती है। आई एम आल्सो वेरी इंस्पायर्ड बाय सीइंग माता जी's great enthusiasm. I hope that
I can facilitate more and more maybe Sanskrit Sambhashana Vargas through Mataji. Mataji is also teaching another batch of children. She is teaching a group of children from one orphanage and also other children. Recently, just 2 days back, some of the senior devotees in our temple, they also wanted to learn Sanskrit Sambhashana. So I will approach, Vandana Mataji will approach in due course of time once they come up with the, when they want to do come up, so that we can organize another online courses, maybe in different small groups. Thank you. Sarvesham Prati. Dhanyavada. धन्यवादाः प्रभुजी। भवान् मम कृते एकं सुअवसरं दत्तवान्, तस्य कृते धन्यवादाः। संस्कृतं पठामः, संस्कृतं पाठयामः। पठनार्थं पाठनं, पाठनार्थं पठनं। यदा वयं संस्कृतं पाठयामः, सम्यक् पठामः, सम्यक् इतोपि अवगच्छामः। वयं सर्वे संस्कृतछात्राः। अहं संस्कृतं सर्वं जानामि इति न, किञ्चित् जानामि, यावत् जानामि तावत् वदामि, केवलं प्रदर्शनं करोमि। भवन्तः स्वयम् एव पठन्ति, अहं न पाठयामि। एतत् संस्कृतस्य वैशिष्ट्यमस्ति। संस्कृतं मधुरमस्ति, संस्कृतं सरलमस्ति। भाषा कदापि कठिना इति न भवति। किं भवति, वयं कदापि संस्कृतस्य श्रवणमत्र नास्ति, अतः संस्कृतं कठिनं, संस्कृतं क्लिष्टम् इति चिन्तयामः। वयं केवलं संस्कृतं पुस्तके पश्यामः। पुस्तकस्य भाषा, भाषणस्य भाषा सर्वदा भिन्ना भवति। वयं जानीमः, इदानीम् आङ्ग्लं पश्यामः, मातृभाषां पश्यामः, सर्वत्र अस्ति एव। पुस्तके भाषा किञ्चित् क्लिष्टा एव भवति। इदानीं वयं प्रथममेव पुस्तकस्य भाषाम् इति पश्यामः, तदा चिन्तयामः, अयि भोः संस्कृतं तु बहु कठिनं। परन्तु यदा संस्कृतेन भाषणं कुर्मः, तदा सर्वदा एव संस्कृतं सरलं, मधुरं, नैव क्लिष्टा न च कठिना। संस्कृतभाषा सरला भाषा, संस्कृतभाषा मधुरा भाषा। केवलं श्रवणं, भाषणम् इत्येव आवश्यकम्। इदानीं वयं संस्कृतस्य सस्यं, लघुसस्यं प्राप्तवन्तः। सर्वं पठितवन्तः, सर्व सामर्थ्यं प्राप्तवन्तः इति नास्ति। लघुसस्यं, बहु लघुसस्यम् एव अस्ति। इदानीं किं कुर्मः, प्रतिदिनम् अभ्यासं कुर्मः, जलसेचनं कुर्मः किल, जलम् आवश्यकमस्ति, भूमौ स्थापयामः, सम्यक् वातावरणं भवति। तस्य कृते किं कुर्मः, वयं निश्चयं कुर्मः, अहं प्रतिदिनं संस्कृतं पठामि, अहं प्रतिदिनं संस्कृतस्य अभ्यासं करोमि। संस्कृतं पठामः, संस्कृतम् अस्ति, अस्माकं संस्कृतिः अस्ति, शास्त्रं वयं सर्वे जानीमः, भागवतं, भगवद्गीता। भाषा का अस्ति, संस्कृतम् अस्ति। संस्कृतं पठामः, अस्माकं संस्कृतिः भवति। अस्माकं संस्कृतिः अस्ति, अग्रिमपरम्परा अस्माकं हंसिनी अस्ति, मन्मै मुरारी अस्ति, अग्रिमपरम्परा अस्ति। धर्मो रक्षति रक्षितः। यदा वयं धर्मस्य रक्षणं कुर्मः, धर्मः अस्माकं रक्षणं करोति। समानरीत्या संस्कृतं वयं पठामः, संस्कृतम् अस्माकं रक्षणं करोति इति अस्ति। वयं संस्कृतस्य रक्षणं कर्तुं न शक्नुमः, संस्कृतम् अस्माकं रक्षणं करोति। अतः वयं सर्वे संस्कृतं पठामः। उत्तमजनाः संस्कृतस्य इच्छा इति तेषाम् इच्छा आगच्छति। अतः वयं सर्वे उत्तमजनाः संस्कृतं पठामः, उत्तमजनाः एव। आरब्धम् उत्तमजनाः न परित्यजन्ति। वयं सर्वे उत्तमजनाः, अतः यत् वयं यस्य आरम्भं कृतवन्तः तत् न त्यजामः, अग्रे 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 पठामः। इदानीं डिम्पल भगिनी प्रवेशस्य कृते पञ्जीकरणं कृतवती। वयं सर्वे अपि कथमपि प्रवेशमिति एव पठामः इति नास्ति, कथमपि संस्कृतं पठामः, संस्कृतम् अस्माकं जीवने भवतु इति वयं निश्चयेन प्रयत्नं कुर्मः। संस्कृतभाषा अस्माकं जननी अस्ति। वयं सरस्वती मातुः चरणे
संस्कृतपठनम् इति कुर्मः चेत् अस्माकं भारतमातुः सेवा भवति, राष्ट्रीयकार्यमस्ति, धर्मस्य कार्यमस्ति, अस्माकं शास्त्रं वयं जानीमः, रत्नानि, संस्कृतशास्त्रं किमस्ति, रत्नमस्ति किल, भागवतं, भगवद्गीता, शास्त्रं, बहुशास्त्रमस्ति, व्याकरणमपि अस्ति, सर्वे व्याकरणं पठितुम् इच्छन्ति, यत्र तस्य कुञ्चिका अस्ति अस्माकं संस्कृतभाषा। इदानीं वयं कुञ्चिका अस्ति इति जानीमः, संस्कृतम् अस्ति इति वयं जानीमः, अग्रे अग्रे इतोपि पठामः, तस्य वर्धनं कुर्मः, सम्यक्तया व्याकरणं पठामः, भाषणसामर्थ्यं सम्पादयामः, अनन्तरं शास्त्रं तु पठामः एव, तत्र क्लेशः एव न भवति, परन्तु तस्य सोपानमस्ति, वयं सोपानस्य अनुसरणं कुर्मः चेत् सरलं, नो चेत् बहु क्लिष्टं भवति। किं कुर्मः, तस्य सोपानं किम् अस्ति, श्रवणं, भाषणं, पठनं, लेखनम् इति सोपानचतुष्टयमस्ति। वयं किं कुर्मः, श्रवणं प्रथमं सोपानमस्ति, भाषणं द्वितीयं सोपानमस्ति, पठनं तृतीयं सोपानमस्ति, अनन्तरम् अस्ति लेखनम्। इदानीं वयं कथं पठामः, एकवारं चिन्तयतु, वयं संस्कृतं कथं पठामः, कोऽपि वक्तुमिच्छति वा, प्रथमं कथं पठामः, डिम्पल् भगिनी कथं पठामः वयं संस्कृतं प्रथममेव, मम नाम। अत्र न, इदानीं साधारणतया संस्कृतं यदा पठामः तदा पठनं, लेखनं पठनं प्रथमम् आगच्छति, तदा तथापि अनुवादपद्धत्या वयं पठामः किल। इदानीं हंसिनी अस्ति, चिन्तयतु, एका बालिका अस्ति, सा मातृभाषां पठति, इदानीं लीला भगिनी मातृभाषया तया सह भाषणं करोति, कथं करोति, पुस्तकं स्वीकरोति, लेखनीं स्वीकरोति, आगच्छतु अहं मातृभाषां पाठयामि, लिखतु, इदानीं एवं न, एवं वदतु, न आगच्छतु इति न, आगच्छति वदतु, एवं वदति वा, न, सा आनन्देन भाषणं करोति, हंसिनी शृणोति, मम जननी एवं वदति, अहमपि वक्तुं प्रयत्नं करोमि, दोषाः भवन्ति एव, तदा जननी न तर्जयति, दोषः मास्तु, एवं मा वदतु, एवं वदति, सा आनन्देन स्नेहेन पाठयति, सा भाषणं करोति, पाठयति अपि न, केवलं प्रदर्शनं करोति, पाठयतु, पश्यतु, जनकः अस्ति, आम् आह्वयतु, आगच्छतु आगच्छतु, उपविशतु, किं खादति, एवं प्रदर्शनं, केवलं भाषणं करोति, हंसिनी शृणोति, नेत्रम् उद्घाट्य पश्यति, आं जननी एवं वदति, तदा सा वक्तुं प्रयत्नं करोति, अनन्तरं मन्दं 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 सा सामर्थ्यं सम्पादयति, तदा वयं किं चिन्तयामः, तस्याः कृते सरलं वा कठिनं वा एवं चिन्तयति वा, न, सा केवलं प्रयत्नं करोति, एकवारं करोति वा, न, द्विवारं करोति वा, न, त्रिवारं करोति वा, न, पुनः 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 वदति, आं प्रभुजी किमपि वदति, वदतु। प्रतिदिनं प्रयत्नं करोतु, संस्कृतं becomes natural language, like everyday language. सत्यं, भारतीयाः, वयं तु सर्वे भारतीयाः, अस्माकं कृते तु संस्कृतं सरलम् एव, अस्माकं भाषासु संस्कृतम् अस्ति एव, 60% 70% संस्कृतम् अस्ति, अस्माकं मराठी भाषा अस्ति, बांग्ला भाषा अस्ति, तमिळ् भाषा अस्ति, सर्वासु भाषासु संस्कृतम् अस्ति। इदानीं वयं द्रष्टुं शक्नुमः, वयं अस्माकं नामानि वयं पश्यामः, जनकः, पूर्णतारा, शर्मिला, सर्वं संस्कृतमेव अस्ति किल, वयं चिन्तयामः, संस्कृतम् अस्माकं मस्तके अस्ति, संस्कृतम् अस्माकं हृदये अस्ति, संस्कृतम् अस्माकं कणे कणे अस्ति, किं नास्ति, केवलं श्रवणं नास्ति, भाषणं नास्ति, तावदेव, जीवायाः अभ्यासः नास्ति, यदा वयं पुनः पुनः उक्त्वा उक्त्वा अभ्यासं कुर्मः, संस्कृतम् अस्माकं, यदा प्रभुजी वदति,
नैसर्गिकभाषा अस्माकं भाषा इति भवति। वयं प्रतिदिनं संस्कृतेन भाषणं कर्तुं शक्नुमः, संस्कृतेन चिन्तयितुं शक्नुमः। यदा चिन्तनं संस्कृतेन भवति तदा अस्माकं मानसपरिवर्तनम् अपि भवति। वयं सर्वे संस्कृतस्य वैशिष्ट्यं जानीमः। स्मरणशक्तिः वर्धते, अस्माकं क्रोधः न्यूनः भवति, आनन्दस्य वर्धनं भवति। वयं सर्वे वदामः किल, यदा वर्गे भवामः संस्कृतं वदामः आनन्दम् अनुभवामः, सत्यं किल? संस्कृतमस्ति, आनन्दम् अस्ति। अतः वयं प्रतिदिनं न्यूनमेव लघु लघु अग्रे अग्रे मन्दं मन्दं गच्छामः, संस्कृतं पठामः, इतोपि अग्रे पठितुम् इच्छामः। लीला भगिनी अस्ति, इदानीम् अग्रे पाठयामः। बालानां कृते हंसिनी अस्ति, तस्याः कृते एव पाठयामः संस्कृतं। तदा संस्कृतं सरलं भवति, मधुरं। सम्यक्? Thank आम्, you so much. वदतु वदतु। We are very, very fortunate to have you as our teacher. I mean, the enthusiasm, the way you, I mean, you started with very simple words and like atra, tatra, and you introduced Kriya Padani, and you basically gave us everything that's needed for us to like good foundation, very, very good foundation. Like you taught us numbers, time, and Chatustayam, all the basics. You covered all the basics, and I mean, it is. We are very fortunate. The way you taught us is. I never thought myself like it will be. I can come this close to Sanskritam. I've never even imagined in my life that I can come close to Sanskritam. Has always been something very like a Deva Bhasha, never like not for us. So I've never thought like I will come this close to Sanskritam. I mean, I did not put much time because of my busy schedules and all. I didn't put much energy, but you gave us very good knowledge and very good foundation. This will, I mean, I promise I want to continue practicing this, and I will revise the whole thing, everything you taught us, and slowly we will try to use this knowledge you gave us to make like a everyday conversation in our home, and hopefully we will pick up on that from that good foundation you gave us, and then you also guided us how we can go forward, like how we can progress. You told us like the next levels, how we can do and how we can take tests and how we can learn those things. So hopefully we will continue that, and then progress in Sanskrit language. And we when we first started, our main goal was like to understand the scriptures, and also we really wanted to give that Sanskrit language to our kids, like Hamsini and or Manmay. So I mean, your class, this last 6 months class, gave us some confidence. Like we never thought we can do it. I never thought like we can even utter a few sentences in Sanskrit. I never thought that, but now, because of your last 6 months, what you have taught us, now it gave us some confidence that we can pick up from there. And if we practice, if we spend some time, there is a possibility we can definitely learn this language, and this is a beautiful language, and we can actually make it our daily, we can use it in our daily life. Yes. धन्यवादः. Thank you so much. Thank you. धन्यवादः। संस्कृतकार्यं मम कार्यमस्ति। एतत् सर्वं संस्कृतभारती इति एका संस्था अस्ति, तस्य सर्वमस्ति। अतः मम अत्र किमपि नास्ति, अहं तत्र एव पठितवती। ये जनाः तत्र पठितुम् इच्छन्ति तत्र गत्वा प्रशिक्षणं स्वीकर्तुं शक्नुवन्ति। अत्र मम किमपि नास्ति, अहं केवलं संस्कृतम्, अहमपि छात्रा इव संस्कृतम् इष्टवती, तत्र गत्वा पठितवती,
अत्र आगत्य पाठयामि, तदपि मम कृते एव पाठनार्थमेव, पठनार्थं, स्वपठनार्थम् अहम् आनन्दम् अनुभवामि इति अस्ति, अधिकं किमपि नास्ति। अतः अहं धन्यवादः इति वदामि। भवन्तः सर्वे आगत्य संस्कृतं पठितवन्तः, मम कृते एकं स्वावसरं दत्तवन्तः, अतः सर्वेषां कृते धन्यवादाः। अग्रे पठन्तु, पाठयन्तु, संस्कृतस्य प्रचारणं कुर्वन्तु। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः माताजि। धन्यवाद। नमस्ते नमस्ते वंदना भगिनी। नमस्ते भगिनी, किमपि वक्तुमिच्छति चेत् कृपया वदतु। अहं तमिळ्नाडुतः अत्र योजितवती, चेन्नैतः। कल्याणरामन् महोदयः इति मम मित्रं प्रेषितवान् अस्ति। अहं संस्कृतभारत्याः कार्यकर्त्री अस्मि। भवन्तः सर्वे नूतनाः इति न दृश्यते वन्दना भगिन्याः पाठनेन कारणेन। सम्यक्, यदा शिशुवत् अपि नास्ति, बालकवत् एव किञ्चित् हयर् ग्रेड् एव अस्ति। भवन्तः सर्वेषां मनसि इतोपि अहं करोमि, सम्भाषणं करोमि इति भगिनी उक्तवती। प्रतिदिनं दैनन्दिनजीवने संस्कृतम् आवश्यकमस्ति। प्रतिदिनं पूजां कुर्मः, पुष्पं स्थापयामि, तीर्थं स्वीकरोमि, तिलकं स्थापयामि, अर्चनां करोमि। एवं यदा यदा वयं ईश्वर प्रकोष्ठं प्रति, देव पूजा प्रकोष्ठं प्रति गच्छामः, संस्कृतेन चिन्तनं। सर्वे प्रतिदिनं स्नानं कुर्वन्ति वा, दीपावली दिने मात्रमेव वा? प्रतिदिनं यदा वयं स्नानं प्रकोष्ठं गच्छामः, लक्षशः चिन्तनानि अत्र आगच्छति। अहं शीघ्रं कार्यालयं गच्छामि, अद्य अहम् आलुकं पचामि, अहं रक्तवर्णवस्त्रं धरामि इति चिन्तनानि, यथेष्ट चिन्तनानि आगच्छति। तस्मिन् समये न्यूनातिन्यूनं निमिषत्रयं निमिषचतुष्टयं वयं संस्कृतेन चिन्तयामः। एवं पूजा निद्रा पूर्वं यदा वयं दूरवाणीं दूरं स्थापयामः, चिन्तनं कुर्मः। प्रातःकाले अहं प्रातःकाले 7 उत्तिष्ठामि, शीघ्रं कार्यालयं गच्छामि, मम पुत्री अद्य विद्यालयं गच्छति वा न वा, श्वः रविवासरः वा शनिवासरः वा, चिन्तनानि निद्रापूर्वं 5 निमिषं प्रतिदिनं कुर्वन्ति। संस्कृतभारत्याः पद्धत्या ये पठन्ति पाठयन्ति, तेषां मुखतः नदीप्रवाहवत् एव आगच्छति। आरम्भे यदा गोमुखतः पतति, ड्राप् बै ड्राप् आगच्छति, किन्तु नदीप्रवाहं भवति। अतः भवन्तः सर्वे बहु इच्छुकाः सन्ति। निश्चयेन भगिनी उक्तवती, आरब्धम् उत्तमजनाः न परित्यजन्ति। वयं सर्वे उत्तमजनाः, अतः क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्। किञ्चित् किञ्चित् वयं ज्ञानं, संस्कृत सम्भाषण ज्ञानम् अग्रे अग्रे वयं पठामः। एक लघु कथां वक्तुं शक्नोमि वा? समयः अस्ति वा? वदामि वा वन्दना भगिनी? आं भगिनी, निश्चयेन। एकः बौद्धभिक्षुकः अस्ति। एकः बौद्धभिक्षुकः अस्ति, तस्य समीपं शिष्यद्वयम् अस्ति। सः बौद्धभिक्षुकः चिन्तयति, अहं तीर्थयात्रां गच्छामि इति चिन्तयति। शिष्यद्वयम् आह्वयति। सः मुष्टिपूर्णम्, एकमुष्टिपूर्णं नवधान्यं ददाति। प्रथमशिष्यस्य कृते एकमुष्टिपूर्णं, द्वितीयशिष्यस्य कृते मुष्टिपूर्णं नवधान्यं ददाति। सः बौद्धभिक्षुकः वदति, हे शिष्य, एतत् धान्यं प्राकृतिकधान्यम्, आर्गानिक् नवधान्यम् अस्ति। एतस्य रक्षणं करोतु, सदुपयोगं करोतु। अहं 6 मासानन्तरम् आगच्छामि इति उक्त्वा सः तीर्थयात्रां प्रति गच्छति। प्रथमशिष्यः मुष्टिपूर्णधान्यं स्वीकरोति। गुरुणा दत्त धान्यमस्ति, प्रसादमस्ति, महाप्रसादमस्ति इति चिन्तयित्वा गृहं गच्छति। गृहे पूजा प्रकोष्ठे एक उत्तम पेटिका, पूजा पेटिकायां स्थापयति। प्रतिदिनम् अर्चनां करोति, दीपाराधनं करोति, सहस्रनामं वदति। एवं प्रतिदिनं तस्य कार्यक्रमः। द्वितीयशिष्यः धान्यं स्वीकृत्य चिन्तयति। गुरुः वाक्यद्वयम् उक्तवान्, एतस्य रक्षणं करोतु, सदुपयोगं करोतु। अहं कथं वा करोमि इति चिन्तयति। तस्य गृहस्य पृष्ठतः यथेष्ट व्यवसाय भूमिः अस्ति। एकम् एकं बीजं स्वीकृत्य वपनं करोति, किञ्चित् किञ्चित् जलं स्थापयति। एकमासाभ्यन्तरे नूतनसस्यानि आगच्छन्ति। मासत्रयम् अनन्तरं लघु लघु सस्यतः बहु बृहत् सस्याः भवन्ति। नवधान्यस्य उत्पत्तिः भवति। सः
सर्वं नवधान्यानि सर्वाणि नवधान्यानि सङ्ग्रहणं करोति, चिन्तयति इतोपि मासद्वयं मासत्रयम् अस्ति गुरुः आगमनार्थम्, एतस्य वितरणं करोमि इति ग्रामजनानाम् आहूय सर्वेषां कृते वितरणं करोति। आर्गानिक् नवधान्यम् अस्ति, 2034 मध्ये एतस्य नवधान्यस्य प्रयोजनम् अधिकं भवति, सर्वे अपि अधिकम् उत्पत्ति कारयन्तु, भवन्तः सर्वे धनमपि आप्नोति, आरोग्यमपि आप्नोति। सर्वे ग्रामजनाः एतस्य उत्पत्तिम् अधिकं करोति। 6 मासाः समाप्ताः भवति, बौद्धभिक्षुकः आगच्छति, प्रथमशिष्यं पृच्छति मम नवधान्यं कुत्र? सः वदति मम गृहम् आगच्छतु इति नयति, गुरोः कृते पेटिकां ददाति, गुरुः पेटिकाम् उद्घाटयति, तत्र लघु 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 कीटाः सन्ति, नवधान्यानि नष्टाः, लघु लघु कीटाः चलन्ति। गुरुः वदति उत्तमम् उक्त्वा पेटिकां ददाति, द्वितीयशिष्यं पृच्छति, सः शिष्यः वदति मम गृहम् आगच्छतु, मम ग्रामम् आगच्छतु इति नयति, तत्र पूर्ण ग्रामजनाः उत्पत्तिं कृत्वा वर्धनं कृत्वा गोडौन्स् मध्ये अधिक नवधान्यानि संरक्षणं कृतवन्तः, सर्वे आरोग्यवन्तः अपि नवधान्यानि खादित्वा। इदानीं सः गुरुः वदति उत्तमम्, सो कथा समाप्तः अस्ति। अस्माकम् एतत् कथाश्रवणं भाषावर्धनार्थमेव। इदानीम् एक क्विज़् अपि अस्ति, प्रथमशिष्यस्य कार्यम् उत्तमं वा द्वितीयस्य श्रेष्ठकार्यं वा? कस्य कार्यं श्रेष्ठतमकार्यं भवति? द्वितीयशिष्ये द्वितीयस्य द्वितीयशिष्यस्य कार्यं श्रेष्ठतरः। न, प्रथमशिष्यस्य कार्यम् उत्तमकार्यं भवति, किन्तु तस्य अत्र जीवाः खादन्ति किल, प्राणिनः बीजं खादन्ति, नवधान्यानि खादन्ति, अत्र एककीटः अधिककीटान् वर्धनं कृतवती, पेटिका पूर्णं कीटाः सन्ति। अस्माकं धर्मः सनातनधर्मे अस्ति जीवकारुण्यं, प्रतिजीवस्य कृते अपि भोजनं ददातु इति भारतीयता मध्ये उक्तमस्ति, भारतधर्मम् अस्ति। किन्तु अत्र तस्य प्रयोगः एक पेटिका पर्यन्तं मात्रमेव, अतः तस्य कार्यम् उत्तमकार्यमस्ति, द्वितीयस्य कार्यम् अत्युत्तमकार्यमस्ति, महाश्रेष्ठतमकार्यमस्ति। कारणं तस्य रक्षणं कृतवान्, उपयोगं कृतवान्, वर्धनं कृतवान्, प्रसारम् अपि कृतवान्। एवं संस्कृतभारत्याः पक्षतः वन्दना भगिन्याः पाठनेन वयं किञ्चित् संस्कृतसम्भाषणं, शास्त्रज्ञाः सन्ति, बहवः पण्डिताः सन्ति, मुखे संस्कृतसम्भाषणं नावगच्छति, अतः वयं सर्वे अपि संस्कृतशिशवः। इदानीं भगिन्या दत्त नवधान्यं स्वीकुर्मः, तस्य रक्षणं कुर्मः, वर्धनं कुर्मः। इदानीं मनस्विनी युव बालिकाः पठन्ति, 2044 मध्ये चिन्तयन्तु, पूर्णप्रपञ्चमपि बहु वसुदैव कुटुम्बकम् इति न, वयं सर्वे तत्र भवामः इति बहु आनन्दकरविषयः भवति। अतः शिशूनां कृते सम्भाषणं पाठयामः, तन्निमित्तं किमपि डिग्री न आवश्यकं, मुखे भाषा आवश्यकम्, एक इच्छा आवश्यकम्। एवं वयं निरन्तरं कार्यं कुर्मः, संस्कृतसेवां कुर्मः, संस्कृतम् अस्मान् रक्षति इति। धन्यवादः भगिनी। अहं स्वामि एतस्य कदापि। नमस्ते, जयतु भारत, जयतु संस्कृतम्। अस्तु प्रभुजी, इदानीं समापयितुं शक्नुमः। अस्तु, भवन्तः अग्रे पठन्तु, यत्र किमपि आवश्यकमस्ति वयं सर्वे स्मः तत्र। अग्रे वर्गम् अपि इच्छन्ति चेत् वयं कर्तुं शक्नुमः, प्रभुजी यथा मार्गदर्शनं करोति तथा। धन्यवादः। धन्यवादः, पुनर्मिलामः।